मूर्ख रणचिन्हम इति मा वद स्मृतिचिन्हम कथयामि तावत् एकां स्मृति एकवारं रात्र अहम् अस्याः राधायाः स्मरणेन अतीव व्याकुलः सत्वरं राधादर्शनार्थं राधागृहं प्रति प्रस्थितः। राधागृहं रात्रौ सत्वरम् अंतर्गृहे राधया सह तस्याः श्वश्रुः सुप्ता आसीत्। अरे राधायाः पतिः तु द्वारकां गतवान्। मया चिन्तितं शनैः राधाम् उत्थाप्य कुञ्जवनं एवमहं गवाक्षात् अन्तर्गत्वा अन्धकारे स्थित्वा शुकशुकिति कृतवान्। राधायाः श्वश्रुः पूर्वमेव जायन्ता। सा राधाम् उत्थाप्य वदत्, राधे कश्चित् मार्जालः आगतः इति भासते। ननु अहं मार्जालः अस्मि वा? अहं तु महाराजः अस्मि। यदा मया पुनः शुकशुक इति कृतं तदा अनया राधया एकः लघु पाषाणखण्डः क्षिप्तः। सः अत्र लग्नः। तस्य अस्ति इयं अतः कथयामि न खलु प्रणचिह्नं परं स्मृतिचिह्नम्। अनन्तकोटि ब्रह्माण्ड नायक श्री कृष्णावतार राधेश्याम महाराज अधुना कथयन्तु, एषा चन्द्राबाई वारं मां पृच्छति, मम कन्यायाः विवाहः कदा भविष्यति। अरे का वार्ता विवाहस्य? तस्याः सौभाग्येन अपि च ईश्वरकृपया नाम अस्माकमेव कृपया जन्मान्तरस्य परमेश्वरस्य प्राप्तिः जाता खलु। तर्हि न खलु अमङ्गलाः विवाहस्य विचारः भवति। भक्तजनः, अधुना अस्माकं समाधिसमयः। अहं तु गच्छामि। अन्तर्गत्वा स्नानस्य सिद्धतां कुरु। त्वमपि तत्रैव गच्छ आशीर्वादः। भोः जनः, श्वः दासभवनी अस्ति। साक्षात् प्रभुरामचन्द्रेण सन्देशः प्रेषितः। गमनं तु अपरिहार्यते। तावत्पर्यन्तं यूयं सर्वे ईश्वरस्य अर्चनायां मग्नाः। अनन्तकोटि ब्रह्माण्ड नायक श्री कृष्णावतार राधेश्याम महाराज